जगन्नाथचरितं मूर्तेः प्रतिष्ठापनम्। अश्वः येन मार्गेण नयति तेन मार्गेण गच्छन् अस्ति विद्यापतिः। कियत्कालम् एवं प्रयाणं प्रवृत्तम् इति तु न ज्ञायते। अन्ते अरण्यं समाप्तम्। विशालः अङ्गप्रदेशः प्राप्तः। इदानीं कस्यां दिशि गन्तव्यम् इति स्पष्टा कल्पना प्राप्ता विद्यापतिना। अतः मनसि निश्चिन्तताभावः उत्पन्नः। समीपे एव तेन स्फटिकसदृशेन जलेन युक्तः तडागः दृष्टः। तडागसमीपं गत्वा अश्वात् अवतीर्य शिलायाः उपरि उपविष्टवान् सः। छाया तु आसीत् एव। ललितया सज्जीकृत्य दत्तं पाथेयं भुक्त्वा जलं पीत्वा किञ्चित् विश्रान्तिं स्वीकृतवान् विद्यापतिः। पुनः अरण्यं दृष्ट्वा विश्वावसुं ललितां च स्मृत्वा मनसि एव तयोः क्षमां प्रार्थयन् अश्वम् आरुह्य राजधानीं प्रति प्रयाणम् आरब्धवान्। सायंकाले सः राजधानीं प्राप्तवान्। विद्यापतेः आगमनं दूरात् एव ज्ञात्वा कश्चन अधिकारी राजानं निवेदितवान्। विद्यापतेः आगमनम् एव प्रतीक्षमाणः राजा सन्तोषेण उत्थाय आगत्य आगच्छतु, भवन्तं प्रतीक्षमाणः एव आसम्। यदर्थं गतं तत् कार्यं सिद्धं वा इति कातरतया पृष्टवान्। महाराज, यस्याः निमित्तम् अहं गतः सः प्रतिमा मया आनीता इति भावयामि। तथापि इति वचनम् अर्धे स्थगितवान् विद्यापतिः। पण्डितवर्य, निस्सङ्कोचं वदतु भोः। सत्कार्यसाधनसमये विघ्नाः समस्याः च सहजाः। भवता का समस्या सम्मुखीकृता वदतु, तस्याः परिहारार्थं यथाशक्तिप्रयत्नं करिष्यामः इति उक्तवान् राजा। प्रभो, मम सङ्कटं परिहर्तुं प्रायः कोऽपि न शक्नोति। एषा मूर्तिः मया चौर्येण आनीता। यः मयि पूर्णतः विश्वस्य महता आदरेण स्वस्य अद्वितीयां कन्यां मह्यं दत्तवान्, सोऽयं महात्मा मया वञ्चितः। तदीया मूर्तिः मया चोरिता। निष्कपटः सः सज्जनः, तस्य पुत्री च मद्विषये किं चिन्तयतः इति न जानामि। क्षमानर्हः परिहाररहितः अपराधः कृतः मया। एतावता मया कृतम् अकार्यं तत्र ज्ञातं स्यात्। सः सज्जनः सर्वनाशः जातः इति भावयन् रुदन् स्यात् इति उक्तवान् विद्यापतिः। शान्तः भवतु विद्यापते। एषा चिन्ता एतत्क्षणे एव भवता परित्यक्तव्या। देवालयनिर्माणार्थं महान् व्ययः कृतः। सुदूरात् शिल्पिनः समागत्य सेवाभावनया कार्यं कृत्वा मन्दिरं निर्मितवन्तः। लोकक्षेमार्थम् एव अस्ति एतत् मन्दिरम्। लोककल्याणकार्ये कस्यचित् एकस्य द्वयोः वा खेदः यदि भवेत् तर्हि तत् गौणम्। अतः भवता चिन्ता न करणीया। अन्यच्च मया स्वप्ने दृष्टं यत् प्रकाशमानः कश्चन दारुखण्डः समुद्रेण तीरम् आनीतः इति। तादृशः दारुखण्डः अद्य प्रातः समुद्रतीरे प्राप्तः। भवता आनीता मूर्तिः विष्णोः अंशेन युक्ता खलु? तं मूर्तिं समुद्रतीरे प्राप्ते दारुखण्डे योजयित्वा आलये प्रतिष्ठापयिष्यामः। भवन्तं यः विश्वासेन दृष्टवान् सः महानुभावः अपि आगत्य तां मूर्तिं पश्यतु। एतेन सः निश्चयेन सन्तुष्टः भविष्यति। भवता कृतः दोषः तेन क्षालितः भविष्यति। अतः खेदः सर्वथा मास्तु भवतः इति उत्साहेन उक्तवान् राजा। तावता तत्र स्थिताः मन्त्रिप्रभृतयः उक्तवन्तः, भवतः योजना युक्ता अस्ति महाराज।
सः दारुखण्डः विग्रहनिर्माणार्थं योग्यः अस्ति इति। अनन्तरक्षणे एव 10 नाविकाः समुद्रतीरं गत्वा जले स्थितं तं दारुखण्डं तीरस्य उपरि आनेतुं प्रयत्नं कृतवन्तः, किन्तु तैः न शक्तम्। तरणचतुराः केचन बलशालिनः दारुखण्डं बलेन नोदितवन्तः, तथापि प्रयोजनं न जातम्। अन्ते दारुखण्डः रज्ज्वा बद्ध्वा रज्जोः अपरम् अन्तं नौकासु बद्ध्वा आकर्षणं कृतम्। तथापि दारुखण्डः अङ्गुलमात्रम् अपि न विचलितः। एतद् दृष्ट्वा सर्वे आश्चर्यचकिताः। अग्रे किं करणीयम् इति न ज्ञातं महाराजेन। विद्यापति मन्त्रिणोः अपि एषा एव स्थितिः। जले प्लवमानः अल्पः दारुखण्डः एवम् अचलः कथम् अभवत् इति राज्ञः चिन्ता। यावत् दारुखण्डः तीरं न प्राप्नोति तावत् अहम् अन्यत्र कुत्रापि न गमिष्यामि इति दृढसङ्कल्पं कृत्वा राजा समुद्रतीरे एव उपविष्टवान्। सायंकालः गतः, रात्रिः आगतः। राज्ञी सुवर्णमयशिबिकया आगत्य राजानं पृष्टवती। प्रातःकालपर्यन्तम् अपि अत्रैव स्थास्यति वा भवान् इति। किं करणीयम् इति न ज्ञायते। अग्रे किं करणीयम् इति यावत् न ज्ञायते तावत् अत्रैव तिष्ठामि इति उक्तवान् राजा। राज्ञी मौनम् आश्रितवती। किञ्चित् कालानन्तरं राजा दारुखण्डं तीरं प्रति आनेतुं प्रयतमानान् उद्दिश्य उक्तवान्, प्रयत्नं स्थगयन्तु इति। अनन्तरं विद्यापतिं स्वसमीपम् आनाय्य सः अपूर्वः दारुखण्डः किमर्थं न चलति इति ज्ञातं मया। भवता आनीतां प्रतिमां यः प्रतिदिनम् अरण्ये पूजयन् आसीत् तस्य महानुभावस्य समीपं मां नयतु इति सूचितवान्। विद्यापतिः मार्गं प्रदर्शयन् अग्रे प्रस्थितवान्। महाराजः मङ्गलद्रव्यैः सह मन्त्रिप्रभृतिभिः प्रमुखैः च सह तम् अनुसृतवान्। ते अरण्यमार्गेण विश्वावसोः वसतिम् उद्दिश्य गतवन्तः। अनन्तरदिने मध्याह्नसमये ते विश्वावसोः वसते पार्श्वे स्थितं पर्वतं प्राप्तवन्तः। सामान्यतः विश्वावसोः वसतिः सदापि शान्ततया युक्ता भवति। अद्यापि तत्र शान्तता अस्ति, किन्तु एषा न सहजा अपि तु विलक्षणा। विषादच्छाया तत्र सर्वत्र प्रसृता अस्ति। प्रतिदिनम् इव सूर्योदयात् पूर्वं गुहां गतः विश्वावसुः अल्पे एव काले प्रत्यागत्य पुत्रीं ललिताम् उद्दिश्य, वत्से, भवत्या पतिः महत् अकार्यं कृतवान् भोः इति वदन् दुःखावेगेन अधः पतितवान्। ललिता दिग्भ्रान्ता सती पितुः समीपं धावितवती। विश्वावसोः किं जातम् इति अजानन्तः सेवकाः तम् अन्तः नीत्वा शैत्योपचारं कृतवन्तः। तदा विश्वावसुः मन्दं नेत्रे उद्घाट्य परितः दृष्ट्वा पुनः नेत्रे निमीलितवान्। किं प्रवृत्तं स्यात् इति तर्कितवती ललिता। परम्परया पूजितः देवविग्रहः विद्यापतिना चौर्येण नीतः, अतः एव मम पितुः एतादृशी गतिः आगता इति ज्ञातवती सा। विद्यापतिः अरण्ये कानिचन दिनानि स्थितवान् यत् तस्य कारणं प्रेमाभिमानादयः न आसन्, अपि तु अन्यदेव आसीत् इति चिन्तयन्ती सा खेदम् अनुभूतवती। अनुवर्तते।